षडन्यासः ॐ मनो ज्योतिर्युगतामाजस्य बृहस्पते नमिमन्तनोर्वरिष्ठञ्जनगुं शमिमन्तधातो विश्वे देवा शय्यमादयन्ताम् ॐ अवोदिर्निः समिधायनानां प्रतिधेनुमिवायति मुखाशं जह्वा इव प्रभयामुज्यानाः प्रभानवः सिस्रतेनाकमक्षं शीर्षे स्वाहा ॐ मूर्धानन्दिवो हरतिं पृथिव्यां वैश्वानरमृताजातमनिर्मा कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः ॐ शिखायै वषटा ॐ मर्माणि ते वर्मणाक्षादयामि सोमस्त्वा राजामृतेनानुवस्ताम्मा उरोर्वरीयो वरुणस्ते गृह्णोतु जयन्तं त्वानुदेवा मदन्तु ॐ कवचाय ॐ विश्वदक्षक्षुरुतविश्वतो मुखो विश्वतो बाहुरुतविश्वदश्वात सम्भाव्यान्तमधिसम्पद्रेद्या वा भूमि जनयन् देव एका ॐ नेत्रत्राय वषटा ॐ मानस्तोके तनये मान आयुखिमानो गोकुमानो अश्वे कुरीरिखः मानो वीरानुद्रभाविनो रेहविक्मान्तः सदमित्वा हवामहे अस्त्राय पटभ्यानम् ॐ मृत्युञ्जय महादेवं त्राहि मां शरणागतं जन्ममृत्युजराव्याधि पीडितं कर्मबन्धनैः ॐ श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीवेदपुरुषाय नमः हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहमयानिर्भदमा त्वमयाशिर्भदम् गायत्रे दृष्टुं जगत्याविष्टुं पङ्क्त्याशः बृहत्कृष्णेः ककुक्षोचिभिः शाम्यान्तत्वा द्विपदाजाश्च चतुपदा श्रीपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः शाम्यान्तत्वा सहस्रोमाः सहछन्दसः आवृतः सहस्रमारिकयः सप्तदैव्यानि पूर्वेकां बन्धामनुदृश्यधीरा अन्वाले वीरेरथियो नरश्मिन्न ॐ यज्ञागतो दूरमुदैति दैवं तदो सुप्तस्य तथैवैति दूरं गमं ज्योतिखं ज्योतिरेकान्तं मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिखिलो यत्ने गृह्णन्ति विदधे कुलीराः जलपूर्वं यक्षमन्तः प्रजानान्तं मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन जन्नस्तायते शक्तहोता तन्मे मनः शिव
कल्पमस्तु यस्मिन् ऋचाः सामजो मुखे यस्मिन् प्रतिष्ठिता रत्नाभा विवाराः यस्मिन् स्थितगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु शुभारतिरश्वानिव जन्मानुज्ञान्ये नीयते शुद्धिर्वाजिन इव प्रतिष्ठन् जगजिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादः शभूमिगं सर्वादशपृथवाद्यतिष्ठदशाङ्गुलं पुरुष एवेदर्गुं सर्वं यद्भूतं यक्षवावियं भूतामृतवश्ये शानो जगन्नेनातिरोहति एतावानस्य महिमातो ध्यायास्य पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयपुरुषः पादोषेह भवत्पुनः ततो विद्वान् विग्रामशासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अतिर्ज्यतपश्चात् भूमिमथो पुरः तस्मादन्या सर्वभूतः सम्प्रेतं बृहदाज्यं तस्मादन्या सर्वभूतारिचः सामानि जनिरे छन्दाघोषे जनिरे तस्मादजायत तस्मादश्वा अजायन्त ये चोभयादतः गावो हजनिरे तस्माज्जात अजावयः तं जगनं बलेः प्रोक्षन् पुरुषं जातमग्रथः तेन देवा अयजन्त साध्यारिकयस्य ये यत्पुरुषं व्यददुः कपिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमोरोपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः पुरो तदस्य वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणाद्योः समवर्ततात् पद्भ्यां भूमृत्तिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवा जन्मतन्वत वसन्तोष्यासीदाज्यं ग्रीक्मयद्मः सरद्धवे सप्तास्यासन् परिधाय स्त्रीः सप्तसमिधः कृताः देवा जज्ञन्तन्वान अवदनन् पुरुषं पशुं जगनेन जन्मयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्दपूर्वे साध्याः सन्ति देवाः अभ्यः संवृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदधद्रूपमेति तन्व्रतस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं
गर्भे अन्तर्जायमानो बहुधा बीजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः आदपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवा अग्रे तद्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यातस्य देवा असंवसे श्रेष्ठते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्याप्तं मायिष्णां निखाणाम् ॐ मयिखाण सर्वलोकं मयिखाण हरिः ॐ आसुः शिशानो बृहवो न भीमो घना घनः क्षोभणस्य रेखणीनां सङ्क्रन्दनो निमिष एकवीरः शतपुंसेन अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण विष्णुना युत्कारेण दुष्यवनेन विष्णुना तदिन्द्रेण जयत ससाध्वञ्जुतो नरैकुवस्तेन विष्णा शैकुवस्तैः शनिकं गिर्वसि सर्वसृष्टा सायुधा इन्द्रो गणेन सर्वं सृष्टयत्सोमपावाहु सर्दुरधन्वा प्रतिहिता वीरस्ता बृहस्पते परिदीया रथेन रक्षोः मित्रान् अपवादमानः प्रभञ्जनसेनाः ब्रह्मिणो जुराजयन्नस्माकमेद्यविता रथानां बलविन्यायस्थवीरः प्रवीरः सहस्वान्वाजी सहमानौग्रः अविवीरो अविश्वा सहोजा जैद्रमिन्द्ररथमातिष्ठ गोविता गोत्रविदं गोविदं वज्रवाहुञ्जयन्तमजमप्रमृणन्तमोजसा हिमपुंसजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुषगुं रवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुष्यवनः मृगनाखाडयोष्माकगुंसेन अवतु प्रयुत्सो इन्द्रवासान्नेधा बृहस्पति दक्षिणाजन्नामुदयेतु सोमः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो जन्त्वग्राम इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता कुसर्दौग्राम महामनसां भुवनच्यवानां भोको देवानां जयतामुदस्तात् उद्धरिकयमघवन्नायुधान्युत्सत्वानां मामकानां मनाकुसि उद्विग्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः संवृते कुध्वजे कुष्माकञ्जायिकावस्था जयन्तो अस्माकं वीरा उत्तरे भवन्तु स्माकु देवा अवताहवेको अमीकाञ्चित्तं प्रतिलोभयन्ति गृहाणां गान्धिव्ये परेहि अभिप्रेहि निर्दाशुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्मसद्वंशिते गच्छामित्रान् प्रपदस्व मामि
काञ्चनो छिकः प्रेता जयता नर इन्द्रो वः सर्वयक्षतो पुरावः सन्तु माहवो नादिव्या यथा सख असौ यासेनां मरुतः परे कामयैति न ओजसा स्पर्धमाना तां ब्रुवत तमसा पुरतेन ददामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः सर्वयक्षतो विश्वाः सर्वयक्षतो मर्माणि ते कर्मणाच्छादयामि सोमत्वा राजा मृतेनानुवस्ताम् पुरोर्परीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु हरि ओं विभ्राट् बृहत्पिबतु सौम्यं मध्वा युद्धदलं नपता वरेहोतं वातयूतो जो अविरक्षति मना प्रजाः पुपोकपुरुधा विराजते उर्यञ्जातवेदसं देवं वहन्ति केतवः ऋषे विश्वाय सूर्यं जेना पावकचक्षसा भुरण्यन्तञ्जना दैव्यावसुर्यो आगतगुंरथेन सूर्यध्वजा मध्वाजनगुं समञ्जाते तं प्रत्नथायं वेनश्चित्रं देवानां तं प्रत्नथा पूर्वथा विश्वते मथा ज्येष्ठता तिम्बरेकादगुं सुरवेदां प्रतीचीनं प्रजनन्दो हसे धुनिमा सुवर्धसे अयं वेनश्चोदयत्कृष्णेगर्भा ज्योतिर्जरायो राजसोऽभिमाने इममपागुं सङ्गमे सोऽर्चस्यसि सुन्नग्रामभिरीयन्ते चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षगुं सूर्यात्मा जगतस्तुकश्च आनैराविर्विरते सुषस्तिर्विश्वानरः सविता देवरेतो अपि यथा जुवानो नक्षथानो विश्वं जगदभिपित्वे मनीका जयति अगच्छ वित्राहन्नुदगा अभिसूर्या सर्वन्तरिन्द्रते वसे धरणि विश्वदरिक्षतो ज्योतिर्विरसि सूर्या विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मदीयाकर्तोर्विततगुं सञ्जभार जलेदयुक्तः हरितः सदस्तादाद्रात्रिवाससनुते शिवस्मै तन्मित्रस्य वरुणस्य भिन्नस्य सूर्योर्रूपं प्रणुते द्योरूपस्ते अनन्तमन्यदुषस्य पाजः कृष्णमन्यद्वरितः संवरन्ति वर्मः असि सूर्यमणादित्यमः असि मास्ते शतो महिमा पनश्यते देवमः असि वत्सूर्यस्रवसामः असि लग्नदेवमः असि मन्ना देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यां श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य वक्षता वसो निजाते जनमान ओजसा प्रतिभागन्नदेधिमा अधिया देवा उदिता सूर्यस्य निरगुं हर्षः विपरीता निरवधियाता तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धु पृथिवी उदयो
शिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचकशी जामिखुं गिरिशन्तहस्ते विवर्गस्तवे शिवाङ्गिर्द्रदां कुरु माहि गुंषीः कुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिदगलैश्वर्गं सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिकक अहिंस सर्वाञ्जं भयं सर्वास्य यातु धान्यो धराचिः परासु असौ यस्ताम्रो अरुणौ तम्रो सुमङ्गलः जे चैनकुं रुद्रा अभितो दिक्षुसरिताः सहस्रशो वैका गुंहेडयीमहे असौ जो वसपति नीलग्रीवो विलोहितः भूतैनां गोपा सदिष्टो मृगयादिना नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीलुके अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्तमुभयो जाम्माजस्यते हस्तैकवः पराता भगवो बपा विद्यन्दनो कवर्धिनो विशल्यो माणवा अनेशन्नस्य जायिकवः पुरुष्यनिखाङ्गलिः जाते हेतिर्मे दुष्टमास्ते बभूवते तयास्मान् विश्वातस्त्वमैक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् प्रेणत्तु विश्वतः अथो जैकोदिस्तवारे अस्मान् विधेहितम् अवततियधनुष्टवर्गं सहस्राक्षसते कुदे निषेर्य शल्यानां मुखा शिवो नः सुमना भव नमस्तमायुधाय नाथताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्षन्तमुतमानौक्षितं मानोपदीः तमातरं मानः प्रियस्तन्वो रुद्रलीरिकः मानस्तोकेतनये मानहायुखिमानो गोकुमानो अस्मे कुरीरिकः मानो वीरानुद्रभाविनो बधिरेह विग्मन्तः सदविद्वाहवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्रिञ्जराय द्विकीमते पतीनां पतये नमो नमो हरिकेशायोपवीदिने पुष्टानां पतये नमो नमो बलुषाय व्याधिने नानां पतये नमो नमो भविष्यहेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय कलीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चे घोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते शत्वनां पतये नमो नमः समानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखाङ्गिणे काकुभायस्ते नानां पतये नमो नमो निचे
पुरीमते तस्कराणां पतये नमो नमः श्रीकारिभ्यो जिघाकुंशद्भ्यो गृणतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चलभ्यो विक्रेन्तानां पतये नमः नमो श्रीगिरे गिरिचराय कुरुञ्चानां पतये नमो नमः कुमभ्यो धन्वायुधशवो नमो नमः तन्वानेभ्यः प्रतिरधानेभ्यः नमो नमः यक्षभ्यो चतुर्भ्यो नमो नमो वृषभ्यो नमो नमः स्वपद्भ्यो जागृतभ्यो नमो नमः स्वयानेभ्यः आसीनेभ्यो नमो नमस्तिष्ठभ्यो धावद्भ्यो नमो नमः शवाभ्यः शवापतिभ्यो नमो नमो श्वेभ्यो स्वपतिभ्यो नमो नमः व्याधिनेभ्यो विविर्यन्तेभ्यो नमो नमः गणाधिभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो व्रातेभ्यो व्रातपतिभ्यो नमो नमो वृषेभ्यो वृषपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो नमो रथभ्यो अरथेभ्यो नमो नमः चतुर्भ्यः सङ्ग्रहेभ्यो नमो नमो माभ्यो अर्भकेभ्यो नमः नमस्तक्षभ्यो रथकारेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यो नमो नमो निकालेभ्यः कुञ्जिष्टेभ्यो नमो नमः समयोभ्यो नमो नमः स्वपतिभ्यो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपतिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो गिरिवृषमाय च कुमते च नमो स्वाय च वामनाय च नमो बृहते च वरखीयसे च नमो वृद्धाय च सविधे च नमो व्याय च प्रथमाय च नमः सवे चाजिराय च नमः शीघ्राय च शीघ्राय च नमः पुण्याय च वश्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पर्वाय च नमो जगन्याय च पुण्याय च नमः सौभ्याय च प्रतिसंजाय च नमो जाम्याय च क्षेम्याय च नमः सौभ्याय च वसन्याय च नमो उर्वजाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः सुखेणाय च सुरथाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृशवे च प्रवेशाय च नमो निखङ्गिरे च पुरीमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुट्याय च पद्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च सर्स्याय च नमो नादेयाय च वैसन्ताय च नमः गोप्याय च वट्याय च नमो वेद्याय च तप्याय च नमो मेद्याय
विद्युतीयाय च नमो वाक्याय च वाक्याय च नमो वाद्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुकाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वाद्याय च वाद्याय च नमः प्रतरणाय चोत्करणाय च नमस्तीर्थ्याय च कुल्याय च नमः सख्याय च भेन्याय च नमः शिखर्याय च प्रवाज्याय च नमः दिग्वंशीलाय च क्षणाय च नमः कवर्दिने च पुलस्ताये च नमः हिरण्याय च प्रबुद्ध्याय च नमो वृज्याय च गोष्ठ्याय च नमस्तल्प्याय च गीर्ज्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गौवरेष्ठाय च नमः सुष्याय च हरिद्याय च नमः पापुषव्याय च नमो लोभ्याय च लोभ्याय च नमः उर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिलते च प्रखिलते च नमः एकभ्यो धनुष्कृतवशवो नमो नमो वः किरीटेभ्यो देवानागुहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः निर्हतेभ्यः द्रापे अन्धस्वते दरिद्रनीललोहित आसां प्रजानां एकां पशूनां मा भेमा रोमोचनः किञ्चन ममता इमा रुद्राय तवसे कपतिने क्षयवीराय प्रभरा महेमतिः यथा समसदिवरे चतुर्वरे विश्वापुष्टाङ्ग्रामे अस्मिन्ननातुरम्मा जाते रुद्रशिवा तनोः शिवा विश्वाः भेखजी शिवा रुद्रस्य भेखजी तया नो गृहजीवसे परिणो रुद्रस्य हे त्रिविणक्तो पर्द्वे कुश्यगोर्मतिरघायोः अवस्थिरामघवद्भ्यस्तानुक्वमेढस्तो कायतनयाय मेढामेढुष्टमशिवतम शिवो नः शुभना भव परमे वृक्षायुधन्निधाय कृतिं वशान आचर पिनाकं विव्रदागहि विकिरद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो नमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि चे रुद्रा अधिभूम्यां माते सहस्रयोजने वदन्वानि तन्वसि अस्मिन्माद्यर्णवेन्तरिक्षे भव अधीते सहस्रयोजने वदन्वानि तन्वसि नीलग्रीवाः शितिकण्ठाधिवगुं रुद्रा उपसृताः ते सहस्रयोजने वदन्वानि तन्वसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते सहस्रयोजने वदन्वानि तन्वसि जे वृक्षे पुष्पिञ्जरा नीलग्रीवा विलोहिताः ते सहस्रयोजने वदन्वानि तन्वसि जे
जेर्वतां पतिरक्षयेरमिदा आयुषुदा ते खागुंसहस्रयो जने वदन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रीकाहस्तानि काङ्गिणः ते खागुंसहस्रयो जने वदन्वानि तन्मसि जेन्ने कुविर्यन्ति पात्रे कुपिवतो जनाङ्गा ते खागुंसहस्रयो जने वधन्वानि तन्मसि जयेतावन्तस्य भूया गुंसश्च दिशो रुद्रामिस्तिरे ते खागुंसहस्रयो जने वधन्वानि तन्मसि नमोस्तुर्भ्यो ये दिवि ये खाम्बरिकमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु रेजन्तिग्मो यस्य नो द्वेष्टितमेघाञ्जं वेदद्मः नमोस्तुर्द्रेभ्यो जेन्तरिक्षे जेखां मातैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेजन्तिग्मो यस्य नो द्वेष्टितमेकाञ्जं वेद्मः नमोस्तुर्भ्यो जे पृथिव्यां जे कामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेजन्तिग्मो यस्य नो द्वेष्टितमेकाञ्जं वेद्मः हरि ओं मा भयपुंसोमव्रते तव मनस्तनो कुविव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः ससुषमिकया तञ्जुगस्वाहैकते रुद्रभागः पुस्ते पशो अवरुद्रमलीमशवदेवं त्र्यम्बकं मा जधानो वस्य स्मर्यधानः श्रेयसु सर्वयधानो व्यवसाययाता भेकजमसि भेकजं गवे स्वाय पुरुखाय भेकजं मा शुभं मेघाय मेघै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनान् मुक्षीयमामुकः एकते रुद्रावशन्तेन परो मूजवतो धीः अवतरधन्वा पिनाकावशः कृतिवासायैवंसन्नः शिवोऽत्रायुभञ्जमदग्नेः पश्यत्रायुगं माजदेवे पुत्रायुगं तन्नो अस्तुत्रायुगं मा शिवो नाम शिवनिदिशे विधानमते तत्तुमामाहिकुं जेः निवर्तयाम्यायुगेनाध्याय प्रजननाय राय श्लोकाय सुप्रजास्वाय सुवीर्याय हरि ओं मा उरस्य भीमश्रवान्तस्य धूमिषः सा सवांशा वयुवाच विक्षिपः स्वाहा अग्निगं हृदयेनाशनिगं हृदयाग्रेण पशुपति कृष्णहृदयेन भवञ्जनाथभवञ्जनमन्यं मन्नुना महादेववन्दः वचस्येन ग्रन्थेवं वनिष्ठुना वसिष्ठहनुः सिंहेनिकोस्याभ्यं पुरल्लोहितेन मित्रगुं सौर्येण द्रव्येनेन्द्रं प्रकीलेन मरुतो बलेन साध्यान् प्रमुदा भोष्य कञ्जको रुद्रस्यन्तः पार्श्व्यं महादेवस्य सर्वनिष्ठो पशुपतेः पुरीततः हरि ओं मा भूर्भुवः स्वः वाजस्य मे प्रसवस्य मे प्रयतिश्च मे प्रशितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जनेन प्रपन्नः
मा प्राणस्य मे पानस्य मे व्यानस्य मे सुषस्य मे चित्तञ्च महादिकञ्च मे वाक्च मे मनस्य मे चक्षुश्च मे श्रोत्रञ्च मे दर्शश्च मे बलञ्च मे जनेन कल्पन्तं ओजश्च मे सहस्य महात्मा च मे तनुश्च मे शर्म च मे वर्म च मे ज्ञानि च मे स्थेनि च मे परोमुखि च मे शरीराणि च महायुष्य मे जरा च मे जनेन कल्पन्तं ज्येष्ठं च महाधिपत्यं च मे मन्युष्य मे कामस्य मे मस्य मे वश्य मे धेमा च मे महिमा च मे गरिमा च मे प्रतिमा च मे परिहिमा च मे द्राघिमा च मे गृहं च मे प्रदिश्य मे जनेन कल्पन्तं सत्यं च मे सदा च मे जगच्च मे धनं च मे विश्वं च मे महस्य मे क्षीरा च मे मोदस्य मे जातं च मे जनिष्यमाणं च मे शोकं च मे सुकृतं च मे जनेन कल्पन्तं ऋतं च मे मृतं च मे युष्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जनेन कल्पन्तं जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महस्य मे संविच्च मे ज्ञातं च मे सोष्य मे प्रसोष्य मे शीलं च मे लयश्च मे जनेन कल्पन्तं सं च मे वयस्य मे प्रियं च मे नुकामस्य मे कामस्य मे सौमनसस्य मे भवस्य मे द्रविणं च मे भद्रं च मे श्रेयस्य मे वशीयस्य मे यशस्य मे जनेन कल्पन्तं ऊर्च मे शोभिता च मे पयश्च मे रसश्च मे भेदं च मे मरुच मे सखिश्च मे समीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च महोदयं च मे जनेन कल्पन्तं रविश्च मे रायश्च मे पुष्पं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चित्तं च मे नं च मे चुच्च मे जनेन कल्पन्तं विद्तं च मे वेद्यं च मे भूतं च मे भविकिं च मे शुभं च मे सुभ्यं च वरिधं च वरिधि च मे गणं च मे गति च मे मति च मे सुमति च मे जनेन कल्पन्तं प्रियश्च मे जवाश्च मे माघश्च मे तिलाश्च मे मृगाश्च मे कल्वाश्च मे प्रियंगाश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जनेन कल्पन्तं अस्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जनेन कल्पन्तं अभिश्च महापश्च मे वीरुदश्च महोकलयश्च मे कृष्णपद्याश्च मे कृष्णपद्याश्च मे ब्राह्मणाश्च मे पशवहारण्याश्च मे वित्तं च मे वृत्ति च मे भूतं च मे बोधि च मे जनेन कल्पन्तं वसु च मे गतिश्च मे कर्म च मे शक्तिश्च मे दशमयेवश्च वैद्या च मे गतिश्च मे जनेन कल्पन्तं अद्विश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे भोगा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे जनेन कल्पन्तं मित्रश्च महेन्द्रश्च मे वारुणश्च महेन्द्रश्च मे धाता च महेन्द्रश्च मे दुष्टा च महेन्द्रश्च मे मारुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जनेन कल्पन्तं पृथिवी च महेन्द्रश्च मे अंतरिक्षं च महेन्द्रश्च मे द्यौश्च महेन्द्रश्च मे समाश्च महेन्द्रश्च मे नक्षत्राणि च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे जनेन कल्पन्तं
नगलवन्तामा अगुंसश्च मे रश्मिश्च मे गार्ग्यश्च मे दीपतिश्च म उपागुंसश्च मे प्रजामश्च महेन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे मन्त्री च मे दिने नगलवन्तामा आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वनरश्च महेन्द्राश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे दिने नगलवन्तामा सुचश्च मे चमसश्च मे वायव्यानि च मे द्रोणकलशश्च मे रावाणश्च मे दिगमणेश्च मे भूतविश्च महाधवनीयश्च मे भेरिश्च मे भरेश्च मे भवितश्च मे स्वगाकारश्च मे दिने नगलवन्तामा अभिश्च मे धारुलश्च मे वश्च मे प्राणश्च मे समेतश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे देवश्च मे मूलयः शुक्रायो दिशिश्च मे दिने नगलवन्तामा भित्तञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे पूर्वश्री बृहदन्तरे च मे दिने नगलवन्तामा एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे दिने नगलवन्तामा चतुर्दश मे षष्ठ मे षष्ठ मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे षष्ठाविंशतिश्च मे षष्ठाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे षट्चत्वारिंशच्च मे दिने नगलवन्तामा त्रयविश्च मे त्रयविश्च मे द्वितीयवाच्च मे द्वितीयोहिश्च मे पञ्चविश्च मे पञ्चविश्च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योहिश्च मे दिने नगलवन्तामा पष्ठवाच्च मे पष्ठोहिश्च मरुषाच्च मे वसाश्च मरिकवश्च मे भेषश्च मे नवाश्च मे धेनुश्च मे दिने नगलवन्तामा भाजाय स्वाहा प्रसवाय स्वाहा पीडाय स्वाहा प्रतवे स्वाहा वसवे स्वाहा पतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा हियन्त्रे रामित्राय जन्तासि यमनहोर्जे त्वा विष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्जने नगलवतां प्राणोजने नगलवतां चक्षुर्जने नगलवतां पुरुषोत्रञ्जने नगलवतां वाक्यजने नगलवतां मनोजने नगलवतां महात्माजने नगलवतां ब्रह्माजने नगलवतां ज्योतिर्जने नगलवतां पुरुषजने नगलवतां पृष्ठञ्जने नगलवतां चन्द्रोजने नगलवतां स्तोमस्य यक्षश्च सामश्चर्यश्च रथन्तरं च स्वदेवा अगन्माविता अभूम प्रजापतेः प्रजा अभूम विश्वा हरिः ओं मारीचं वाचं प्रपद्ये मनोजयो प्रपद्ये सामप्राणं प्रपद्ये चक्षुः
जातम्
ब्रह्मा शिवो मे अस्तु सदा शिवम् ॐ शिवो नाम शिवरितिस्ते पिता नमस्ते अस्तु माहित्वं श्रीः निवर्तयाम्यायोगेनाद्याय प्रजननाय रायस्वोगाय सुप्रयास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितुर्दुरितानि पराशुव जलपदनान्तान्नाशुव ॐ यो शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगं शान्ति शान्तिरेव शान्ति क्षमा शान्तिरेधि ॐ सर्वे काम्बा एकवेदानागो रसो यत्साम सर्वे कामे वैनमेतत् वेदानागो रसेना विकिञ्चति ॐ शान्ति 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 अनेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर महारुद्रा प्रियन्तां नमः ॐ साम्ब सदाशिवार्पणमस्तु ॐ साम्ब सदाशिवार्पणमस्तु ॐ साम्ब सदाशिवार्पणमस्तु ॐ मनोजोदृयुगदामास्य बृहस्पतिर्ननिमन्तनो वरिष्ठञ्जनवंशनिमन्तधातो विश्वे देवाशयमादयन्तामो प्रतिष्ठाय नमः ॐ अवोदिभिः समिधाजनानां प्रतिधेनुमिवाय धीमुखाशम्मा जवायुव प्रभयामज्जियाना प्रभानवः श्रदेनागमक्षं शीर्षे स्वाहा ॐ मूर्धानं दिवो अरतिं पृथिव्यां वैश्वानरमृतः जातमनिं कविकुं सम्राजमतिथिं जनानामासन्न पात्रं जनयन्त देवाः ॐ मर्माणिते वर्मणाक्षादयामि सोमस्त्वा राजामृतेनानुस्ताम पुरोर्वरीयो वरुणस्ते गृणोतु ययन्तं त्वानुदेवा मदन्तु ॐ कवचाय ॐ विश्वदक्षक्षोरोदं विश्वदो मुखो विश्वदो आहुरुदं विश्वदस्वादं सम्भाव्यां नमति सम्पदरे द्यावा भूमि जनयं देव एका ॐ नित्रत्राय वोषका ॐ मानस्तो चेतनये मान आयुकिमानो लोकुमानो अश्वे पुरीरिका मानो वीरानुद्रभामिनो पदीरे अभिमन्तः शतमित्वा हवामहे अस्त्राय फट ध्यानम् ॐ मृत्युञ्जय महादेव त्राहि मां शरणागता जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धनै ॐ ज्वालामालिन्यै नमः सर्वोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि ॐ इदग्गं हरेः प्रयाणं मे अस्तु दशवीरगुं सर्वगणकुलस्थले आत्मशनि प्रयाशनि पशुशनि लोकसन्नभयशनि अग्निः प्रजां बहुलां मे करोत्पन्नं पयोरेतो अस्मान् ॐ जय शिव ओंकार भोले भज शिव ओंकार ब्रह्मा विष्णु सदा शिव भोले भोलेनाथ
अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरे श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं हरे हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे जलेन शीतलीकरणं पुष्पैदेवादिवन्दनम् आरोग्यार्थे आत्मादिवन्दनम् आरोग्यार्थे देवादिवन्दनम् आरतिग्रहणम् ॐ यज्ञेनायजन्तदेवास्तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः स्वजन्तपूर्वे साध्याः सन्ति देवाः हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् हरिः ॐ कात्यायन्यै च विद्महे कन्याकुमारै च धीमहि तन्नो दुर्गा प्रचोदयात् हरिः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ॐ महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् सेवन्ति कामकुलचम्पटपाटलब्जै पुन्नागजातिकरवीररसालपुष्पै बिल्वाप्रभालतुलसीदलमञ्जरी त्वां पूजयामि जगदीश्वर मे प्रसीद नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणं परमेश्वर मन्त्रपुष्पाञ्जलिं समर्पयामि भूर्भुवस्वावाहि प्रतिष्ठितदेवी देवतायै नमः ॐ ये तीर्थानि प्रचरन्ति श्रीकास्तानि गङ्गिराते गागुसाश्रयोजनेव धन्वानि तन्मसि यानि कानि जपानि जन्मान्तरितानि च तानि सर्वाणि नश्यन्तो प्रदक्षिणायां पदे पदे प्रार्थयेत ॐ आवाहनं न जानामि तवार्चनां पूजां चैव न जानामि क्षम्यतां परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे अपराधसहस्राणि क्रियन्ते हरिनिशं मया दासोऽयमिति मां मत्वा क्षम्यतां परमेश्वर पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां पार्वतीनाथ सर्वपापहरो मम यदाक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित्
शंकर भगवान की यज्ञ नारायण भगवान की नवग्रह भगवान की गंगा मैया की यमुना मैया की सरस्वती मैया की तीर्थराज प्रयाग की चक्रमाधव भगवान की वेणी माधव भगवान की सोमेश्वर भगवान की मणिकानेश्वर भगवान की सिद्धेश्वर भगवान की मुक्तेश्वर भगवान की हरे हनुमान की अपने माता पिता की गुरुदेव भगवान की आदि गुरु शंकराचार्य भगवान की महर्षि महेश योगी की सभी ब्राह्मण देवताओं की धर्म की अधर्म का प्राणियों में विश्व का गौ माता की सत्य सनातन धर्म की जय पार्वती पतये हर हर महादेव।